संतोषः परमं सुखम् इति विषयम् अवलम्ब्य वच्मि। अस्मिन् संसारे सर्वे जनाः सुखमिच्छन्ति, सुखार्थाय प्रयत्नमपि कुर्वन्ति। अनेनैव ये विषयाः अत्र वर्तन्ते तेषां ग्रहणं कुर्वन्ति, उपभोगञ्च कुर्वन्ति। परञ्च शास्त्रेषु कथितमस्ति यत् विषयानाम् उपभोगाय ये जनाः प्रवृत्ताः भवन्ति ते शान्त्या न वसन्ति। उपभोगेन शान्तिः नायाति, अनेन विषयाणाम् उपभोगाय प्रवृत्तिः न स्वतन्त्ररूपेण कार्या। श्रीमद्भगवद्गीतायाम् उक्तमस्ति यत् यथा कोऽपि अग्नौ घृतं ददाति तदा अग्निः प्रज्वलिता भवति, अधिका प्रज्वलिता भवति। एवमेव यथा यथा कोऽपि विषयान् गृह्णाति, उपभोगश्च करोति, तस्य उपभोगवृत्तिः अधिका वर्धते। अनया उपभोगवृत्तया अशान्तिरायाति, अशान्तेस्तु कुतः सुखम्। अनेनैव कथितं यत् संतोषः एव परमं सुखम्। एकस्मिन् अन्यस्मिन् स्थाने उक्तमस्ति यत् संतोषः कथं, केन रूपेण, किं कार्यम् येन संतोषः भवतु। तत्र उक्तमस्ति अगत्वा तत्र उक्तमस्ति यत् अकृत्वा परसन्तापम् अगत्वा खलमन्दिरम् अनुल्लङ्घ्य सतां वाक्यं यल्लब्धं तदपि वहु। अनेनैव संतोषः आयाति। अन्यच्च ईशावास्योपनिषदि संकेतो वर्तते, ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगति तेन त्यक्तेन भुञ्जीथा मा गृधा कस्यसि धनम्। यत् अस्माकं कृते अस्ति तदेव भोक्तव्यम्, अन्यस्य कस्यापि किमपि न इच्छा करणीया। अनेन जीवनेन मनुष्यः सुखं प्राप्नुयात्, शान्तिरायाति, शान्त्या च जीवनं चलति। अनेन कथितमस्ति यत् संतोषः परमं सुखम् इति। धन्यवादः।